भर्तृहरिवैराग्यशतकं तृष्णादूषणं भ्रान्तम् अनेकदुर्गविषमं प्राप्तं न किञ्चित्फलं त्यक्त्वा जातिकुलाभिमानमुचितं सेवा कृता निष्फला भुक्तम मानविवद्धितं परद्रुहे श्वाशं कया काकवत तृष्णे झृम्भसि पाप कर्मपिषुने नाद्यापि संतुष्यसि उत्खातम निधिशं कया क्षितितलं ध्रातागिरिर्धातवः निस्तीर्णः सरितां पतिः नृपतयो यत्नेन संसेविताः मन्त्राराधन तत्परेण मनसा नीताः स्मशाने निशाः प्राप्तः काणवराट कोऽपि न मया सकामा भव खलोलावा सोढ़ कथमी तदाराधनपर निगृह्याम हसीमी शून्य न मनसा कृत विभ प्रतिहत धिया मंजलिशे मोघाशे किम् अपरमतो नर्तयसि माम् अमेषां प्राणानां तुलितविसिनी पत्रपयसा कृते किं नास्माभिर्विगलितविवेकैर्व्यवसितं यदाढ्यानामग्रे द्रविणमदनिस्संयमनसाम् कृतं वीतव्रीडैर्निजगुणकथापातकमपि क्षान्तं न क्षमया गृहोचितसुखं त्यक्तं न सन्तोषतः सोढो दुस्सहशीतवात तपन क्लेशो न तप्त तप ध्यातम वित्तमहर्निशम नियमित प्राणैर्न शंभो पदम तत्कर्म भोगा न भुक्ता वयमेव भुक्ताः तपो न तप्तं वयमेव तप्ताः कालो न यातो वयमेव याताः तृष्णा न जीर्णा वयमेव जीर्णाः वळिभिर्मुखमाक्रान्तं पलितैरङ्कितं शिरः गात्राणि शिथिलायन्ते तृष्णैकातरुणायते निवृत्ता भोगेच्छा पुरुषबहुमानोऽपि गलितः स्वमानाः स्वर्याताः सपदि सुहृदो जीवितसमाः शनैर्यष्ट्युत्थानं घनतिमिररुद्धे च नयने अहो मूढः कायः तदपि मरणापाय चकितः आशा नदी मनोरथजला तृष्णातरङ्गाकुला रागग्राहवती वितर्कविहगा धैर्यद्रुमध्वंसिनी मोहावर्तसुदुस्तरातिगहना रोतुङ्गचिन्ता तटी तस्याः पारगता विशुद्धमनसो नन्दन्ति योगीश्वराः